श्रीराम। नत्वा सर्वे महात्मानं, नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः, ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण, विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन, किष्किन्धामभ्युपागमन। नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः, नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन, विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन। नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन। सुग्रीवो वानरश्रेष्ठो, सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं, दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण, पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं, किष्किन्धां प्राविशत्पुरीं। सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं, सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं, पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं। सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीम्। रामेण सर्वकामैश्च, रामेण सर्वकामैश्च यथार्हं प्रतिपूजितः, यथार्हं प्रतिपूजितः विभीषणोऽपि धर्मात्मा, विभीषणोऽपि धर्मात्मा सहतैर्नैर्नृतर्षभैः, सहतैर्नैर्नृतर्षभैः लब्ध्वा कुलधनं राजा, लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः, लङ्कां प्रायाद्विभीषणः। रामेण सर्वकामैश्च यथार्हं प्रतिपूजितः, रामेण सर्वकामैश्च यथार्हं प्रतिपूजितः विभीषणोऽपि धर्मात्मा सहतैर्नैर्नृतर्षभैः, विभीषणोऽपि धर्मात्मा सहतैर्नैर्नृतर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः, लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः। रामेण सर्वकामैश्च यथार्हं प्रतिपूजितः विभीषणोऽपि धर्मात्मा सहतैर्नैर्नृतर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः। स राज्यमखिलं, स राज्यमखिलं शासन्निहतारिर्महायशाः, शासन्निहतारिर्महायशाः राघवः परमोदारः, राघवः परमोदारः शशासा परया मुदा, शशासा परया मुदा। स राज्यमखिलं शासन्निहतारिर्महायशाः, स राज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारः शशासा परया मुदा, राघवः परमोदारः शशासा परया मुदा। स राज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारः शशासा परया मुदा। उवाच लक्ष्मणं रामो, उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः, धर्मज्ञं धर्मवत्सलः। उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः, उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः।